क्षेदप्रात्रायदन्याददेशान्द्रौ प्रतन्येतभिषायेव तस्यो आहरं सविदेवतस्यान्द्रायदन्यबन्धप्राणादिव्याधा प्रदस्यो भद्रन् नादेभ्यासवनोपदन्यात्रायदन्यकृबन्धप्रसविदेवतस्या देशपदेवतस्यो भद्रन् देशपदेनाददेशान्द्रायदन्यकृते आश्पदो वदस्यान्द्रायदन्यकृपादिभ्योस्पतन्ये शिखरे यावदन्याददस्यान्द्रायदन्यकृपम् अहरं सविदेवतस्यान्द्रायदन्यकृपणो उत्करं वेवासि सर्वं देवतस्यान्द्रायदन्यकृदेवतस्यो दाश्वदेवतस्या मकरन्नभिदेवतस्यान्द्रायदन्यकृपादभ्यो संवत्सेनारूपादन्याददेशान् शिखिरेवतस्यान्द्रायदन्यकृपेणाभ्यो संवत्सेना उपरेभ्यो संवत्सविदेवतस्यो वज्रन्नम्बत्सविदेवत्रो वस्यन् संवत्सविदे तस्रो वज्रन्दविदेवतस्यान्द्रायदन्यकृपणे आस्पदेवतस्यान्द्रायदन्यसविदेवतस्यो वज्रन्नदेभ्यः संवत्सो नारूपादन्याददेशान्द्रायदन्यकृपे अभिम्बदेभ्यः संवत्सोनात्रायदन्यकृपणे लहरम्बभिषेवतस्यान्द्रायदन्यशम्भेदतस्यो वज्रन् नगरारूपादन्याददेशान्द्रायदन्यकृपणेभ्यो संवत्सतेभ्यो सदस्या शोषणाददेशान्द्रायदन्यशोषणा शेष्पदेवतस्यो वज्रन्नम्बेवतस्यान्द्रायदन्यकृपे अहरं सविदेवतस्यान्द्रायदन्यकृपणे योवतस्याः लब्रारूपादन्याददेशान्द्रायदन्यकृपे अहरं सविदेवतस्यान्द्रायदन्यकृपणे योवतस्याः अश्माहं भगविदेवतस्यो बुक्रेवतस्यान्द्रायदन्यकृपणदेवतस्यान्द्रायदन्यकृपणं सिभ्येवतस्यो वज्रन्नादेभ्यः समनो वदन्यात् नहाम्बोष्वदेवतस्यो वज्रन्नादेभ्यः समनो वदन्यात्रायदन्यकृपे आहरं पूर्णारूपादन्यप्रवरान् नक्रार्वादप्रवरान् सदैवतस्यो वदस्याना लिखेभ्यः संवत्सविदेवतस्य अंगं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताङ्गविभूतिरङ्गपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवदाय मुक्तामुदविदने वदने मुरारे क्षेमत्रपात्रगदागदानीं मालाश्रितोर्मधुहरीव महोद्बलेय सामे श्रियं सिततु सागरसम्भवाय आमे लीलाक्षमणिगम्यमुखामुकुन्दम् आनन्दकन्तमणिमेषणम् अङ्गनतरुणम् आगेष्णपुष्पनेत्रं भूज्यै भुजङ्गशयाङ्गनाय भास्वन्तरे मधुसुधासुधकौस्तुभेय कौस्तुभेय हारावतीव हरिनीलमयिल्लिबाधि कामप्रदा कदक्षमाला कल्याणमावतु मे कमलायललयाय देवदेवगलस्वतसिञ्जदीदि साहंबरीति शशिशेखरवल्लभेदि सृष्टिस्थिति प्रलयकालिनी संस्थिताय शिष्यदेवतस्यो वज्रन्नादेभ्यः समनो वदन्यात्रायदन्यदहे सुशेषाभ्यासदे सुशेषाभ्यासदा सुशेषाभ्यान्यो वदभ्यन्न विदेवत